ऋषिरुवाच निशम्येति वचः शुम्बः स तदा चण्डमुण्डयोः प्रेषयामा च सुग्रीवन् दूतम् देव्या महासुरम् इति चेति च वक्तव्या सागत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यम् त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेऽतिशोभने सा देवी तान् श्लक्ष्णम् मधुरया गिर दूत उवाच देविदैत्येश्वरशुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहम् प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यारिः स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलम् मम देवावशानुगाः यज्ञभागानहम् सर्वानुपाष्णामि पृथक् पृथक् त्रैलोक्येवरत्नानि मम वह्यान्यशेषतः तथैव गजरत्नम् च हृतम् देवेन्द्रवाहनम्भूतम् क्षीरोदमथ नोद्भूतमश्वरत्नम् ममामरैः नो उच्चैश्रवससंयम् तत् प्रणिपत्य समर्पितम्